ॐ गङ्गणपते नमः। ॐ यज्ञेन यज्ञमयजन्त देवा स्तानि धर्माणि प्रथमान्यासन्न ते गणागं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः। ॐ राजाधिराजाय प्रसन्नचायिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं वौज्यं साराज्यं वैराज्यं पारमेष्यं राज्यं महाराज्यमहाधिपत्यमयं समन्तपर्याः ईशा सार्वभौमः सार्वायुषः आं धातापरार्धात् पृथिव्यै समुद्रपर्यन्तायाः एकरादितिः तदप्येष श्लोको विहितो मरुतः परिवेष्टारो मरुतश्चाभिसङ्गतिः आविश्यतस्य कामप्रे विश्वे देवा सभासदहिते एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। अनेन षोडशोपचाराणि समर्पयामि। पुष्पादिदेवादिवन्दनम् यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि प्रदक्षन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माणां पापात्मा पापसम्भव त्राहि मां कृपया देव शरणागतवत्सल अन्यथा शरणं नास्ति तमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष परमेश्वर यत्पूजितं मया देव परिपूर्णं तदस्तु मे। पुष्पादिदेवादिवन्दनं नैवेद्यं समर्पयामि। ॐ प्राणाय स्वाहा प्राणाय इदं नमः अपानाय स्वाहा अपानाय इदं नमः ध्यानाय स्वाहा ध्यानाय इदं नमः व्यानाय स्वाहा व्यानाय इदं नमः उदानाय स्वाहा उदानाय इदं नमः समानाय स्वाहा समानाय इदं नमः। मध्यमध्यपाणे समर्पयामि। पूर्वाभोजनम् उत्तराभोजनं समर्पयामि। अनेककोटि नमस्कारं समर्पयामि।